नमस्कार। मैं डॉक्टर राजकुमार संस्कृत सौर्यम चैनल में आप सभी विद्वज्जन सभी छात्र छात्राओं का हार्दिक स्वागत करता हूं। यदि आप मेरे चैनल पे पहली बार आए हों तो मेरे चैनल को सब्सक्राइब लाइक कर लें, जिससे संस्कृत के सभी ग्रंथों का पंक्तिशः अध्ययन एवं विशिष्ट व्याख्यान को सुन सकें, श्रवण कर सकें, उसका लाभ उठा सकें। संस्कृत के प्रचार प्रसार के लिए इस वीडियो को आप अधिक से अधिक शेयर करें, जिससे सभी संस्कृत अनुरागियों को इसका लाभ मिल सके। आज के विशिष्ट वक्ता का मैं संस्कृत सौर्यम चैनल में हृदय से हार्दिक स्वागत एवं अभिनंदन करता हूं। आइए हम एक विशिष्ट व्याख्यान की तरफ चलते हैं। धन्यवाद। अस्यां व्याख्यानमालायां आदौ तावत् संस्कृतशौर्यस्य शौर्यम् अभिनन्दामि। शास्त्रपरम्परायाः संरक्षणाय संस्कृतशौर्येण नितरां श्लाघ्यम् अवदानं विहितम्। अहं नाट्यशास्त्रविषये किञ्चित् एतेषु व्याख्यानेषु विवेचनं करिष्ये। इदं प्रथमं व्याख्यानं वर्तते अस्याः व्याख्यानमालायाः। अस्मिन् व्याख्याने नाट्यशास्त्रस्य प्रारम्भिकं परिचयमेव केवलम् अहं दातुम् इच्छामि। अनन्तरं च प्रत्यध्यायम् अध्यायानुसारेण नाट्यशास्त्रस्य यथा सर्वाङ्गीणं विवेचनं भवेत् तथा अहं यतिष्ये। किं नाम नाट्यशास्त्रम् इति आदौ तावत् प्रश्नः। नाट्यशास्त्रं नाम कश्चन ग्रन्थविशेषो वर्तते इति वयं जानीमः। यस्य कर्ता प्रवक्ता वा भरतमुनिः वर्तते इति तु नाट्यशास्त्रं नाम यः ग्रन्थः वर्तते नाट्यशास्त्रं नाम यः ग्रन्थः वर्तते तस्य प्रथमायामेव कारिकायाम् एतत् सूचितम्। प्रथमा कारिका का वर्तते? नाट्यशास्त्रं प्रवक्ष्यामि ब्रह्मणा यदुदीरितं प्रणम्य शिरसा देवौ पितामह महेश्वरौ। देवौ पितामह महेश्वरौ शिरसा प्रणम्य नाट्यशास्त्रं प्रवक्ष्यामि कथयिष्यामि। ब्रह्मणा यद् उदीरितं, यद् ब्रह्मणा परमेष्ठिना विधात्रा उदीरितम् उदाहरणीकृतम् उदाहृतम् इत्यपि पाठः अयमपि पाठः वर्तते। ब्रह्मणा पूर्वं प्रोक्तम् उदाहरणीकृतं वा नाट्यशास्त्रम् अहं भरतमुनिः प्रवक्ष्यामि कथयिष्यामि इति प्रथमायां कारिकायामेव तत्र नाट्यशास्त्र नाम्नि ग्रन्थे निगदितम्। अतएव भरतमुनिः प्रवक्ता, तेन प्रोक्तं नाट्यशास्त्रम्। एतेन किम् आयाति? एतेन नाट्यशास्त्रं नाम प्रोक्तः ग्रन्थः वर्तते। यथा कालिदासस्य रघुवंश महाकाव्यं, कुमारसम्भव महाकाव्यं वा यथा मेघदूतं वा तस्य वर्तते, तथा तेन विरचितम् इदं नास्ति, प्रोक्तं वर्तते। यस्मिन् काले नाट्यशास्त्रं प्रणीतं प्रोक्तं वा तस्मिन् काले तु लेखनीमादाय ग्रन्थं नैव लिखति ग्रन्थकारः, सः कथयति, प्रवक्ता भवति। तो भरतमुनिः प्रवक्ता अत्र वर्तते। बह्व्यः कोटयः भवन्ति ग्रन्थानाम् अस्माकं परम्परायां। केचन ग्रन्थाः श्रुतिविशेषाः भवन्ति, श्रौताः भवन्ति, ते श्रूयन्ते। केचन ग्रन्थाः प्रोक्ताः भवन्ति, तेषां प्रवक्तारो भवन्ति। आगमग्रन्थाः ये भवन्ति ते प्रोक्ताः भवन्ति। आगतं गिरिशवक्त्रात् गतं च गिरिजानने इति आगमस्य लक्षणं कृतं। तो गिरीशेन शंकरेण प्रोक्तं गिरिजायाः पार्वत्याः मुखे च वदने च पुनः धारितं, तादृशः ग्रन्थः आगमः भवति, आगमविशेषः भवति। एवमेव भरतमुनिना प्रोक्तं नाट्यशास्त्रं तस्य शिष्यैः धारितं, पुनः विशदीकृतं, पुनः व्याख्यातं। तादृशः अयं ग्रन्थः वर्तते नाट्यशास्त्रम्।
अतएव केचन आचार्याः अत्र विप्रतिपद्यन्ते यदियं भरतमुनेः कृतिर्नास्ति। अत्र तु स्वयमेव भरतमुनिः क्वचित् अहं भरतमुनिः अत्र वक्ता अस्मि प्रवक्ष्यामि इति कथयति। अनन्तरं च सः भरतः एवं कृतवान् इति अन्यपुरुषरूपेणापि भरतमुनेः वर्णनम् अत्र कृतम्। अस्मिन् नाट्यशास्त्रे एव बहुषु स्थलेषु भरतमुनिः अन्यपुरुषरूपेण वर्णितः। क्वचित् क्वचित् उत्तमपुरुषरूपेणापि वर्णितः। यद् अहम् एवं कृतवान्, मया एवं नाट्यम् अनुष्ठितं, मया एवं नाट्यं प्रदर्शितम् इत्यपि भरतमुनिः कथयति। अतएव पुरातनकालेपि केचन आचार्याः नाट्यशास्त्रपरम्परायां तादृशाः आसन् ये एवं मतं प्रकटयन्ति स्म यद् इयं भरतमुनेः कृतिः नास्ति, बहुभिः इयं कृतिः प्रणीता, बहुभिः जनैः एतत् शास्त्रं प्रणीतम्। आधुनिकाः विद्वांसोऽपि बहवः एवमेव कथयन्ति। अभिनवगुप्तपादः येन 11 शतके अभिनवभारतीति महती टीका नाट्यशास्त्रमधिकृत्य लिखिता, सः कथयति यत् एते नास्तिकदुर्योपाध्यायाः सन्ति, ये एवं मतं प्रकटीकुर्वन्ति यत् नाट्यशास्त्रं भरतमुनिः कृतं नास्ति, ते तु नास्तिकाः, नास्तिकदुर्योपाध्यायाः सर्वे सन्ति। अस्माकं तु भरतमुनौ आस्था वर्तते, तस्य इयं कृतिः इति वर्तते। यथा सम्पूर्णमपि महाभारतं व्यासस्य कृतिः वर्तते, व्यासस्य नाम्नैव ज्ञायते, तथैव सम्पूर्णमपि नाट्यशास्त्रं भरतस्य कृतिः, भरतस्य नाम्ना च ज्ञायते इति परम्परा वर्तते। या अन्या दृष्टिः वर्तते सा आधुनिकी दृष्टिः वर्तते। ऊनविंश शतके विंश शतके यैः विद्वद्भिः नाट्यशास्त्रस्य अनुशीलनं कृतं तेषां दृष्टिः वर्तते, अथवा प्राचीनकालेपि नास्तिकानाम् आचार्याम् एतादृशी मतिः दृश्यते। इयम् एका परंपरा वर्तते, नाट्यशास्त्रविषये पारंपरिकी मतिः वर्तते, अन्या च नास्तिकी मतिः, आधुनिकी मतिर्वा वर्तते। एतद् मतद्वयं वर्तते। प्रत्येकं मतं सत्यं भवति। परमार्थधिया तु भरतमुनिः एव प्रणेता वर्तते। आधुनिकदृष्ट्या ये कथयन्ति यत् भरतमुनिः प्रणेता नास्ति, तस्य शिष्यैः विस्तारितम्, अन्यैः विस्तारितं प्रणीतं वा, तेषामपि व्यवहारदृशा कथनं सत्यम् इति अस्माभिः मन्तव्यम्। अतएव नाट्यशास्त्रे क्वचित् क्वचित् बहवः प्रसंगाः, नाना सिद्धान्ताः प्रतिपादिताः वर्तन्ते, किन्तु तत्र अन्वितिरपि वर्तते। सा अन्वितिः आचार्येण अभिनवगुप्तेन प्रदर्श्यते। तो अस्माभिः प्रायशः अभिनवगुप्तस्य मतं समाद्रियते, यतोहि नाट्यशास्त्रं नाम एकं समन्वितं शास्त्रं वर्तते। नाट्यमधिकृत्य कृतं शास्त्रं नाट्यशास्त्रम्। विषयः कः वर्तते नाट्यशास्त्रस्य? यत् नाट्यम् अस्य विषयः। अत्र प्रोक्तृत्वेन क्वचित् आनुवंश्याः श्लोकाः सन्ति, क्वचित् कारिकाः सन्ति। मया एतद् स्मर्यते, इमे आनुवंश्याः श्लोकाः, पारंपरिकाः श्लोकाः, वंशपरम्परया प्राप्ताः श्लोकाः मया स्मर्यन्ते इति भरतमुनिः कथयति। तेन आनुवंश्याः श्लोकाः अपि नाना स्थलेषु उद्ध्रियन्ते, तस्य कथनेषु, तस्य व्याख्यानेषु। एवमेव अत्र संग्रह, कारिका, निरुक्तम् एतेपि अत्र प्रतिपाद्यन्ते अस्मिन् नाट्यशास्त्रे। निदर्शनम् अपि अत्र भवति। तो सूत्रमपि अत्र, सूत्राण्यपि क्वचित् सन्ति। यथा विभावानुभाव व्यभिचारी संयोगात् रस निष्पत्तिः इति सूत्रम् इति भरतमुनिः 6 अध्याये कथयति। तो क्वचित् सूत्राणि सन्ति, क्वचित् भाष्यं गद्ये वर्तते, क्वचित् संग्रह संकलनं, ये नाना कोटयः सन्ति नाट्यस्य, तेषां संकलनं, नामग्रहणं क्रियते इति उद्देश्य प्रयोगः अत्र वर्तते। अनन्तरं निरुक्तमपि अत्र भवति। तो साकल्येन सूत्रं, भाष्यं, संग्रह, कारिका, निरुक्तम्, आनुवंश्याः श्लोकाः, निदर्शनं च इति 7 स्तराः नाट्यशास्त्रस्य संरचनायाः भवन्ति। यतोहि वार्तालापे भरतमुनिना यद्यत् कथितं तत् सर्वम् अत्र समाविष्टम्। परस्ताच्च भरतमुनिना यत् कथितं तत् तस्य शिष्यैः संकलितं स्यात्, ग्रन्थरूपेण निर्मितं स्यात्, किन्तु ते शिष्यास्तु स्वगुरुनाम्नैव एतां कृतिं व्यवहरन्ति, जानन्ति। अतएव परंपरा भरतमुनि प्रणीतं नाट्यशास्त्रमिति मतं स्वीकरोति। किन्तु तत्र
वैविध्यं वैपुल्यं नाना स्तराणि च संरचनायाः सन्ति इत्यपि सत्यं वर्तते। नाट्यस्य शास्त्रं नाट्यशास्त्रं शास्त्रं किं भवति? शंशनात् शास्त्रं शासनाच्च शास्त्रं शंशनमपि भवति शास्त्रे। तो शंशनं नाम किं? नाट्यस्य शंशनं नाट्ये एवं एवं भवति। नाट्यं कथं क्रियते, कथं पूर्वं क्रियते स्म, कथम् इदानीं क्रियते, नाट्यस्य प्रयोगाः कथं भवन्ति इति सर्वं शंशनं विवरणं विशदीकरणम् एतदपि शास्त्रं भवति। शासनात् शास्त्रं तत्र अनुशासनं भवति। नटानां केषाम् अनुशासनं भवति? नटानाम् अनुशासनं। यतोहि नटानां समूहः नाट्यं, नटानां कर्म भावो वा नाट्यं, नटानां समूहोऽपि नाट्यम्। अतएव केषाम् अनुशासनाय एतत् शास्त्रं प्रणीतं, नटानाम् अनुशासनाय एतत् शास्त्रं प्रणीतम् इति तु कवीनामपि अनुशासनाय क्वचित् अत्र निर्देशाः सन्ति। यतोहि कवयः नाटकानि लिखन्ति, प्रणयन्ति, तो तेऽपि शासनीयाः भवन्ति। अतएव अभिनवगुप्तः कथयति यत् कविनट शिक्षार्थमेवेदं सर्वं प्रकरणम्। एतत् सर्वं प्रकरणम्, एतत् सर्वं शास्त्रं कविनट शिक्षार्थं, कवीनां नटानां च शिक्षार्थं, तेषां प्रशिक्षणार्थं वा वर्तते इति अस्य शास्त्रस्य अधिकारः अत्र अस्माभिः सूचितः। अनन्तरं च नाट्यं नाम किम् इति गम्भीरः विषयः वर्तते। यद्यपि एकं परस्मिन् व्याख्याने क्वचित् द्वितीये व्याख्याने वा किं नाम नाट्यम् इति अहं प्रथमाध्यायम् अनुसृत्य विस्तरशः प्रतिपादयिष्यामि, किन्तु नाट्यस्य यदि शास्त्रं वर्तते तर्हि नाट्यं नाम किम् इति प्रथमं ज्ञेयं। नाट्यं नाम ज्ञानं। यद् अस्माभिः नाट्यरूपेण प्रयुज्यते तस्य ज्ञानं नाट्यं, तस्य बोधो नाट्यं भवति। तद्विषये प्रणीतं शास्त्रं नाट्यशास्त्रं भवति इति द्वे संज्ञे अत्र नाट्यशास्त्रे प्रयुक्ते। नाट्यवेदः नाट्यशास्त्रं च। नाट्यं नाम यत् शाश्वतिकं ज्ञानं वर्तते, नाट्यविषये यत् अनादिकालात् मानवजातौ यत् ज्ञानम् अनुस्यूतं वर्तते, मानवजातौ संस्काररूपेण यत् ज्ञानम् अनुस्यूतं सातत्येन परम्परया वा समायातं वर्तते, तद् ज्ञानं तु नाट्यवेदः। यथा वेदाः शाश्वतिकं ज्ञानं तत्र तेषु वेदेषु भवति, वेदो हि नाम शाश्वतं ज्ञानं। तो नाट्यस्य यत् शाश्वतं ज्ञानं स तु नाट्यवेदः। तं ज्ञानम् आश्रित्य किञ्चित् शास्त्रं यदि प्रणीयते तत्तु नाट्यशास्त्रं स्यात्। प्रथमे एव अध्याये नाट्यवेद इति संज्ञायाः प्रायशः 14 वारं प्रयोगः भरतमुनिना विहितः। नाट्यवेदः कथं ब्रह्मन् उत्पन्नः कस्य वा कृते इति प्रश्नः क्रियते मुनिभिः भरतमुनेः समक्षं यत् अयं नाट्यवेदः कथम् उत्पन्नः। तो सर्वे जानन्ति यत् नाट्यं नाम किं? नाट्यं नाम वेदः। प्रत्युवाच ततो वाक्यं नाट्यवेद कथां प्रति। अनन्तरं च भरतमुनिः प्रत्युवाच, उत्तरं ददौ कं विषयम् अवलम्ब्य? नाट्यवेदस्य कथाम् अधिकृत्य असौ प्रत्युवाच। अत्रापि नाट्यवेदः श्रूयतां नाट्यवेदस्य संभवो ब्रह्म निर्मितः। ब्रह्मणा निर्मितस्य नाट्यवेदस्य संभवः, उत्पत्तिः, प्रादुर्भावः कथं जातः इति अहं कथयामि। तो एवमेव नाट्यवेद शब्दस्य प्रयोगः बाहुल्येन कृतः, किन्तु नाट्यवेदो नाम अन्यः, नाट्यशास्त्रं नाम अन्यत् इति अस्माभिः ज्ञेयम्। नाट्यवेदस्तु ब्रह्मणा विहितम्, अतएव तस्य कर्ता मनुष्यः कश्चन नास्ति। यथा वेदाः अपौरुषेयाः इति मन्यन्ते, तो तेषां कर्ता कश्चन मनुष्यः न वर्तते इति परम्परा वर्तते। तथैव नाट्यं नाम यः वेदः वर्तते तस्य कर्ता कोऽपि नास्ति। तत्तु शाश्वतिकं ज्ञानं भवति, वेदतुल्यं तद् भवति। अपरोऽपि वेदः नाट्यवेदः। तथा 4 वेदाः सन्ति, अयं च नाट्यवेदः पंचमो वेदः इत्यपि नाट्यशास्त्रे असकृत् वर्णितं। तस्मात् सृजा परं वेदं पंचमं सार्ववर्णिकं। पंचमं सार्ववर्णिकं वेदं सृज इति तत्र कथितम्। अन्ये ये वेदाः सन्ति ते सार्ववर्णिकाः न सन्ति। सर्वेषां वर्णानां, चतुर्णामपि वर्णानां कृते ते न सन्ति, ते द्विजानां कृते स्युः।
अयं यः पञ्चमः वेदः वर्तते स तु सर्वेषां वर्णानां चतुर्णामपि वर्णानां स्त्रीशूद्रजातीनामपि कृते तथैव उपादेयं तथैव आनन्दप्रदं वर्तते यथा अन्ये ते वेदाः केवलं द्विजानां कृते उपादेयाः सन्ति इति। तो वेदस्तु अयमपि वर्तते किन्तु अयं सार्ववर्णिकः पञ्चमो वेदः इत्यपि अस्य नाट्यवेदस्य परिभाषा लक्षणं वा। नाट्यवेदं ततश्चक्रे चतुर्वेदाङ्गसम्भवम् इति षोडश्यां कारिकायां भरतमुनिना वर्णितं यद् ब्रह्मणा नाट्यवेदो निर्मितः चतुर्णां वेदानां सारम् आदाय एवं भगवता सृष्टो ब्रह्मणा सर्ववेदिना उत्पाद्य नाट्यवेदं तु ब्रह्मोवाच सुरेश्वरम्। नाट्यवेदस्य निर्माणं कृत्वा सः इन्द्रम् उवाचेदस्य प्रयोगः करणीयः। तो नाट्यवेदः सृष्टे अनादिकालादेव उत्पन्नः तस्य प्रयोगं यदा यदा कुर्वन्ति मानवाः तदा तदा तु ऐतिहासिकी घटना भवति। इयं तु इतिहास बहिः वर्तते। नाट्यवेदस्तु सनातनं ज्ञानं यद् वर्तते स तु इतिहासस्य परिधौ नैव परापतति नैव विश्रान्तो भवति इति अस्माकं परम्परायाः मान्यता वर्तते इति। तस्य नाट्यवेदस्य उपदेशः क्रियते यथा तत्र ब्रह्मा कथयति कुशला ये विदग्धाश्च प्रगल्भाश्च जितश्रमाः ते स्वयं नाट्यसंज्ञो हि वेदः संक्राम्यतां त्वया। अयं नाट्यवेदः केषु केषु संक्राम्यः केभ्यः केभ्यः अस्य उपदेशः दीयेत क्रियेत ये कुशलाः सन्ति विदग्धाः सन्ति प्रगल्भाः सन्ति जितश्रमाः सन्ति। अत्र अधिकारिवर्णनम् अपि प्रथमे अध्याये कृतं। प्रथमायां कारिकायां तु सूचितं यद् अधिकारिणः के सन्ति नटाः सन्ति यतोहि नाट्यानां समूहो नाट्यं नटानां कृते अयं ग्रन्थः विशिष्य प्रणीतः वर्तते। ते अस्य अधिकारिणः सन्ति ते पात्रं भवन्ति किन्तु तेषां लक्षणमपि देयं यथा वेदान्तग्रन्थेषु मुमुक्षोः लक्षणं दीयते क्षमादिषट्कसम्पत्ति इत्यादिकं यत्र साधनचतुष्टयसम्पन्नः प्रमाता अधिकारी भवति तथैव अत्र नटानां लक्षणानि बहुशः प्रतिपादितानि। प्रथमे अध्यायेपि प्रतिपादितानि कवीनामपि लक्षणानि यत्र प्रतिपादितानि। तो के अस्य अधिकारिणः सन्ति इति अत्र वर्णितं। तो तेभ्यः नाट्यवेदस्य उपदेशो देयः। यदा उपदेशः दीयते तदा शास्त्रं भवति। तो नाट्यवेदस्य उपदेशं क्रियमाणं शास्त्रायते अन्यथा तु यत् शाश्वतिकं ज्ञानं सनातनकालेन आयाति तत्तु वेदसंज्ञप्तं भवति इति अत्र किमपि अन्तरं विहितं नाट्यवेद नाट्यशास्त्रयोः। अतएव भरतमुनिः कथयति पञ्चविंशतितमायां कारिकायां तत्रैव यद् आज्ञापितो विदित्वाहं नाट्यवेदं पितामहात् पुत्रान् अध्यापयामास। यदा ब्रह्मणा अहम् आज्ञप्तः यत् अस्य उपदेशः त्वया करणीयः अयं तु वेदः एतत्तु शाश्वतिकं ज्ञानम् अस्य उपदेशस्त्वया करणीयः इति यदा ब्रह्मणा अहम् आज्ञप्तः तदा मया स्वपुत्राः अध्यापिताः। तस्य शिष्याः एव तस्य पुत्राः आसन् यतोहि अयं तु ब्रह्मचारी वर्तते अस्य तु स्त्रियादिकं नैव वर्णितं दारादिकं नैव वर्णितम्। अतएव तस्य 100 पुत्राः आसन् 100 ये शिष्याः आसन् ते एव तस्य पुत्राः। तो तान् पुत्रान् अहम् अध्यापयामास इति भरतमुनिः पञ्चविंशतितमायां कारिकायाम् अत्र कथयति। यदा उपदेशः क्रियते अनन्तरं प्रयोगोऽपि स्यात्। ब्रह्मणा अयमेव आदेशः यत् प्रथमम् उपदेशो देयः अनन्तरं च प्रयोगः अपि कार्यः। प्रयोगः कदा करणीयः इति तत्रैव प्रथमे अध्याये एव वर्णितं यदयं महेन्द्रस्य इन्द्रस्य उत्सवः प्रवर्तते इन्द्रोत्सवः प्रवर्तते। अस्मिन् उत्सवे नाट्यस्य प्रयोगः करणीयः। यदा उपदेशः दत्तः शास्त्रे तदा अस्य चरितार्थता प्रयोगेण स्यात् इति तत्र प्रस्तावः प्रकल्पो वा समुदैति। अतएव इन्द्रमहोत्सवे इन्द्रमः इति उत्सवे सुराणाम् इच्छया सुरेच्छया देवानाम् इच्छया नाट्यवेदः प्रयुक्तः प्रयुज्यमानो नाट्यवेदः इति तस्य अन्यत् स्वरूपं भवति। ज्ञानरूपेण ध्रियमाणः ज्ञानरूपेण उपदिश्यमानः अनन्तरं च प्रयुज्यमानः इति उभयथापि स्वरूपं नाट्यस्य अत्र वर्णितं। तो नाट्यशास्त्रे नाट्यस्य सर्वं ज्ञानं विश्रान्तं वर्तते। नाट्यविषये यद्यद् अस्माभिः ज्ञेयं
तत्सर्वं वर्णितं वर्तते। तो नाट्यं नाम किं? नाट्यं काव्यमपि भवति। यतोहि तत्र प्रथमं तु कविना काव्यरूपेण तस्य सृष्टिः क्रियते, अनन्तरं च तस्य प्रयोगः भवति। तो काव्यं च द्विविधं भवति, श्रव्यं च दृश्यं च। तो दृश्यं यत् काव्यं भवति तदेव नाट्यं भवति। तदेव काव्यस्यापि अत्र वर्णनं कृतं, नाट्यप्रयोगस्यापि अत्र वर्णनं कृतं। तो एतत् नाट्यशास्त्रं नाम यः ग्रन्थः वर्तते स अस्माकं परम्परायाम् एतादृशः आद्यः ग्रन्थः वर्तते यत्र नाट्यस्य सर्वे विषयाः वर्णिताः सन्ति, काव्यस्यापि सर्वे विषयाः अत्र वर्णिताः सन्ति। यतोहि काव्ये एव नाट्यमपि विश्राम्यति। यदा काव्यस्य विचारं कुर्मः तदा श्रव्यकाव्यतया नाट्यं तत्रैव विश्राम्यति। यदा प्रयोगः क्रियते नाट्यस्य तत्र वाचिकाभिनये काव्यं विश्राम्यति। इति नाट्यकाव्ययोः अन्तरनुस्यूतत्वं भवति। तो तत्र तेषां सामञ्जस्यम् एवं भवति नाट्ये। अतएव नाट्यशास्त्रे काव्यस्य सर्वे विषयाः वर्णिताः भवन्ति, तथैव नाट्यस्य प्रयोगदृष्ट्यापि सर्वे विषयाः वर्णिताः भवन्ति। एवं च बहुत्र नाट्यवेदस्य अत्र विवृतिः प्रदत्ता नाट्यशास्त्रे। तेन वेदो नाम किं? नाट्यस्य यत् शाश्वतिकं ज्ञानं स एव वेदः, तस्यापि अत्र उपदेशः दत्तः, तस्य प्रयोगः वर्णितः, शंशनमपि कृतम्। एतादृशः अयं ग्रन्थः नाट्यशास्त्रः वर्तते। इदानीं च नाट्यशास्त्रे किं किं कथं वर्णितम् इति सामान्यपरिचयरूपेण अहं किञ्चित् वच्मि। अत्र प्रथमे एव अध्याये, यतोहि अस्माभिः कथितं यत् अयं ग्रन्थः संवादरूपः वर्तते, प्रोक्तः ग्रन्थः वर्तते। यदि प्रोक्तः ग्रन्थः वर्तते तर्हि कश्चन प्रवक्ता भवति, केचन श्रोतारः भवन्ति, तो तेन संवादः भवति। यथा आगमेषु संवादाः भवन्ति, तत्र भगवान् शङ्करः आगमस्य प्रवक्ता भवति। सः कथयति, पार्वती वा अन्ये वा जनाः शृण्वन्ति, ते श्रोतारः भवन्ति। एवमेव सनत्कुमारादिभिरपि आगमानां प्रवचनं क्रियते, ते प्रवक्तारः भवन्ति। अन्ये मुनयः तेषां श्रोतारः भवन्ति। तथैव अत्र भरतमुनिः प्रवक्ता, अन्ये च मुनयः श्रोतारः इति संहितारूपेण आगमरूपेण नाट्यशास्त्रस्य रचना जाता। तो केचन मुनयः भरतं तत्र उपासर्पन् इति द्वितीयायां कारिकायां वर्णितं। कदाचित् अनध्याये इति तत्र कथितं, अनध्याये कदाचित् तु आत्रेय प्रमुखाः मुनयः भरतम् उपासर्पन् इति द्वितीयायां कारिकायां वर्णितं। तो केचन आत्रेय प्रमुखाः मुनयः भरतम् उपागच्छन् ते नाट्यविषयकान् प्रश्नान् तस्य समक्षम् उपस्थापितवन्तः इति द्वितीयायां कारिकायां यद् वर्णनं कृतं, तेन संवादस्य आरम्भः जायते। कान् प्रश्नान् ते उपस्थापितवन्तः। यतोहि भरतमुनिः नाट्यशास्त्रं जानाति, नाट्यवेदस्य असौ धारकः वर्तते। ब्रह्मणा यद् नाट्यवेदं निर्मितं, ब्रह्मणा इदं प्रथमतया भरतमुनये एव नाट्यवेदस्य ज्ञानं प्रादायि। तो अन्ये ये मुनयः सन्ति ते नाट्यं नैव जानन्ति, ते सांख्यं वा मीमांसां वा वेदान्तं वा कदाचित् जानीयुः, किन्तु नाट्यं नैव जानन्ति। अतएव तेषां मनसि जिज्ञासा प्रादुर्भूता, यदयं भरतमुनिः नाट्यस्य तत्र विख्याता वर्तते, विशेषेण ज्ञाता वर्तते, नाट्यविशारदोऽयं वर्तते, नाट्यशास्त्रम् अयं शिक्षयति, नाट्यस्य प्रयोगान् अपि अयं शिक्षयति स्वान् शिष्यान् पुत्रान् वा। वयं तु नैव जानीमः कीदृशः नाट्यवेदः भवति। अतएव नाट्यवेदस्य ज्ञानाय अस्माभिः भरतमुनिः प्रष्टव्यः इति धिया ते कदाचित् अनध्याये दिवसे भरतमुनिम् उपाजग्मुः इति तत्र वर्णितं। तो अनध्याय दिवसः आसीत् इत्यपि तत्र कथितम्। एतेन ज्ञायते यत् भरतमुनिः निरन्तरं स्वाध्यायं करोति, शिष्यांश्च वेदस्य उपदेशं करोति। वेदः तस्य कृते कः वर्तते? नाट्यवेदः। तो शिष्यान् असौ नाट्यवेदम् अध्यापयति। नाट्यवेदं न केवलम् उपदिशति, तस्य प्रयोगमपि तैः कारयति इति भरतमुनिः कश्चन एतादृशी महती विभूतिर्वर्तते अस्यां परम्परायां। तो असौ अस्माकं विश्वनाट्यपरम्परायाः प्रथमः नाट्यनिर्देशकः, प्रथमः नाट्यप्रवक्ता अपि वर्तते। यतोहि एतावत् प्राचीनं पुस्तकं नाट्यशास्त्रविषये अन्यस्मिन् देशे क्वचिदपि नास्ति। प्रायशः 2500 पुरातने काले क्वचित् एतत् नाट्यशास्त्रं नाम ग्रन्थं सङ्गृहीतं। ततोपि प्राक् भरतमुनिः
क्वचित् अभवत् तेन प्रोक्तं तत्यन्तं प्राचीनकाले प्रायशः यदा वैदिककालः पर्यवसीते तस्मिन् काले कश्चन भरतमुनिः नाट्यशास्त्रम् उपदिदेश। तस्य उपदेशाः सङ्कलिताः नाट्यशास्त्रसंज्ञां जग्मुः। एतावत् प्राचीनः ग्रन्थः अन्यस्मिन् कस्मिंश्चिदपि देशे नास्ति यत्र नाट्यशास्त्रस्य सर्वाङ्गीणं विवेचनं कृतं स्यात्। एतादृशः भरतमुनिः वर्तते, अत एव अन्ये ये मुनयः सन्ति ते तस्य समीपं गत्वा जिज्ञासवः तत्र जिज्ञासुभावेन जिज्ञासया तस्य समीपं ते गच्छन्ति, प्रश्नान् च कुर्वन्ति। के प्रश्नाः तेषां सन्ति? नाट्यवेदः कथं ब्रह्मन् उत्पन्नः कस्य वा कृते, कत्यङ्गः, किं प्रमाणश्च, प्रयोगश्चास्य कीदृशः। सर्वमेतद् यथातत्त्वं भगवन् वक्तुमर्हति, भगवन् वक्तुमर्हसि इति चतुर्थायां पञ्चम्यां च कारिकायां प्रोक्तं। नाट्यशास्त्रे कारिकाः सन्ति, श्लोकाः वा सन्ति, आनुवंशिकाः श्लोकाः अपि मध्ये मध्ये सन्ति, यथा मया कथितं सूत्रं क्वचित् क्वचित् वर्तते। तो इयं कारिका श्लोकद्वयं वा वर्तते, कारिके श्लोकौ वा वर्तेते। तत्र पञ्चप्रश्नाः मुनिभिः उपस्थापिताः निगदिताः सन्ति। तो नाट्यवेदं कथं ब्रह्मन्, नाट्यवेदः कथम् उत्पन्नः इति प्रथमः प्रश्नः। कस्य वा कृते उत्पन्नः इति द्वितीयः प्रश्नः। कत्यङ्गः, कति अङ्गानि अस्य नाट्यवेदस्य सन्ति इति तृतीयः प्रश्नः। किं प्रमाणश्च, अस्य नाट्यवेदस्य प्रमाणं किम् इति चतुर्थः प्रश्नः। प्रयोगश्चास्य कीदृशः, अस्य प्रयोगः कथं भवति इति पञ्चमः प्रश्नः वर्तते। इति पञ्चप्रश्नाः तैः मुनिभिः भरतमुने समक्षम् उपस्थापिताः। तेषां समाधानाय भरतमुनिना यद्यत् कथितं तेनैव नाट्यशास्त्रं निर्मितम् इति नाट्यशास्त्रस्य स्वरूपं सामान्यतया अस्माभिः ज्ञेयम्। अनन्तरं च पञ्चानां प्रश्नानां समाधानाय यद्यत् कथितं भरतमुनिना तत्र प्रतिप्रश्नाः तैः विहिताः। यद् क्वचित् तत्र रङ्गदैवतपूजनस्य चर्चा कृता भरतमुनिना, तदा प्रश्नः उत्थितः यद् रङ्गदैवतपूजनं नाम किं भवति, तस्य स्वरूपं वर्णनीयं। पूर्वरङ्गस्य क्वचित् चर्चा तेन विहिता, पूर्वरङ्गो नाम किं, तस्य स्वरूपं वर्णनीयम् इति संवादात्मके अस्मिन् ग्रन्थे प्रश्नानां समाधानं पुनश्च प्रतिप्रश्नानाम् उत्थापनं वा, अनन्तरं च तेषां पुनः समाधानम्, अनन्तरं च पुनः संवादः इति एतादृशी संरचना अस्य नाट्यशास्त्रस्य वर्तते। तेन भरतमुने यत् समग्रं ज्ञानं वर्तते तत् एतेषु संवादेषु अनुस्यूतं वर्तते, संग्रहीतं वा वर्तते। तो नाट्यवेदः कथम् उत्पन्नः, कस्य कृते उत्पन्नः, कति अस्य अङ्गानि सन्ति, अस्य प्रमाणानि कानि कानि सन्ति, अस्य प्रयोगः कथं भवति इति पञ्च ये प्रश्नाः सन्ति। तेषां समाधाने यद्यद् भरतमुनिना कथितं तेनैव नाट्यशास्त्रं निर्मितम्। अत एव अत्र काचन अन्वितिः वर्तते, यतोहि सर्वेपि प्रश्नाः अनुस्यूताः परस्परं सम्बद्धाः सन्ति। तेषां समाधानाय भरतमुनिः यद्यत् कथयति तत्रापि अन्वितिः वर्तते, एकसूत्रता वर्तते। अत एव समग्रमपि नाट्यशास्त्रम् एकान्वितं वर्तते। अत एव अभिनवगुप्तः कथयति यत् इदं महावाक्यं वर्तते, यतोहि अत्र अन्वितिः वर्तते, आकाङ्क्षा योग्यता सन्निधि सर्वेषु वाक्येषु वर्तते। अत एव महावाक्यायमानम् एतत् शास्त्रं वर्तते इति अभिनवगुप्तः स्थापयति, तस्य इयं स्थापना वर्तते। किन्तु भरतमुनिना यद्यत् कथितं तत्र विषयविशेषस्य प्रतिपादनं सर्वत्र तत्र शास्त्रधिया साकल्येन प्रतिपादनम् इति कृत्वा तत्र शास्त्रनिर्वाहः सम्यक् जातः। प्रश्नाः प्रतिप्रश्नाः समाधानम् इति तत्र वर्तते। एतेषां माध्यमेनैव तत्र शास्त्रस्य निर्वाहः साकल्येन जातः। तो प्रथमः यः प्रश्नः, नाट्यवेदः कथम् उत्पन्नः, अस्य समाधानं प्रथमे अध्याये एव विहितं। तो नाट्योत्पत्तिः इत्यपि अस्य प्रथमाध्यायस्य संज्ञा क्वचित् प्रचलति। यद्यपि केवलं नाट्योत्पत्तिः अत्र नाट्योत्पत्तिरेव अत्र केवलं नैव वर्णिता, अन्येपि बहवः विषयाः वर्णिताः। नाट्यस्य स्वरूपम् अत्यन्तमेव विशदम् अत्र वर्णितं, नाट्यस्य माहात्म्यमपि अत्र कीर्तितं।
यतो हि अनुबन्धचतुष्टयमपि अत्र निरूपणीयं वर्तते। शास्त्रस्य आरम्भः प्रथमे अध्याये जातः। अतएव नाट्यस्य कीदृशं स्वरूपं वर्तते, तस्य कीदृशं माहात्म्यं वर्तते, तत्र कथं प्रवर्तनीयं, के तत्र प्रवर्तेरन् इत्यपि तत्र वर्णितम्। अनन्तरं च उत्पत्तिः कथं नाट्यस्य सञ्जाता इति प्रथमः प्रश्नः यः भरतमुनिं प्रति तैः मुनिभिः कृतः, तस्य समाधानम् अत्र विहितं। तच्च अन्यस्मिन् व्याख्याने अहं विस्तरशः प्रतिपादयामि। नाट्योत्पत्तिः कथं वर्णिता वर्तते नाट्ये। द्वितीयः यः प्रश्नः वर्तते, कस्य वा कृते वर्णितः, कस्य वा कृते सृष्टिः अस्य नाट्यवेदस्य जाता इति। तु अधिकारिणः के सन्ति? यथा मया कथितं यत् प्रथमे एव अध्याये अस्य समाधानं विहितं। कुशला ये, विदग्धा ये, जितश्रमाः ये सन्ति, संकल्पवन्तः ये सन्ति, संशितव्रताश्च इत्यपि तत्र कथितं। ये व्रतस्थाः भवन्ति, अतः सर्वैः नाट्यस्य अनुष्ठानं कर्तुं नैव शक्यते। अहं तु यत्किञ्चित् प्रशिक्षणं प्राप्तवान्, अतएव रङ्गमञ्चे अहं किमपि नाट्यं करोमि इति कृत्वा यत्किमपि करोति स तु नाट्यशास्त्रनदीष्णः अभिनेता वा नटो वा न भवति। स्वेच्छया स्वैरं यत्किमपि कुर्यात्, किन्तु तपस्वीवत् भवेत्। अतो हि नाट्यस्य प्रयोगो नाम काचन तपश्चर्या इति। ये तपश्चर्यायां प्रवर्तिता भवन्ति, यज्ञभावनया तत्र नाट्यस्य ये प्रयोगं कुर्वन्ति, ते एव अस्य अधिकारिणः भवन्ति। अतएव यज्ञेन सम्मितं एतत् रङ्गदेवतपूजनम् इत्यपि तत्र कथितं। प्रथमे एव अध्याये तत्र कथितं यद् यज्ञस्वरूपं वर्तते। सर्वमपि नाट्यं निखिलोऽपि नाट्यप्रयोगः यज्ञस्वरूपः वर्तते, यज्ञात्मकम् अस्य रूपं वर्तते। तो यथा यज्ञे वस्तुतः देवेभ्यः सर्वं समर्प्य आनन्त्यम् अवाप्यते, अपूर्वस्य तत्र निष्पत्तिर्भवति, तथैव नाट्येऽपि संकीर्णं स्वकीयं व्यक्तित्वं समर्प्य आनन्त्यम् अवाप्यते, अपूर्वस्य च तत्र सृष्टिर्जायते इति कृत्वा यज्ञात्मकता नाट्यस्य भवति। तो यज्ञस्यापि अधिकारिणो भवन्ति, वेदान्तस्यापि यथा अधिकारिणो भवन्ति, तथैव नाट्यस्यापि अधिकारिणो भवन्ति इति अधिकारिप्रतिपादनम् अत्र विहितं। किन्तु ये नाट्यम् अवलोकयन्ति तेऽप्यस्य अधिकारिणो भवन्ति, यतो हि तेषामेव कृते वस्तुतः नाट्यस्य अनुष्ठानं भवति, प्रयोगाः भवन्ति। अतएव सर्वेपि जनाः अस्य अधिकारिणः स्युः ये नाट्यावलोकनाय समायान्ति, किन्तु तेषामपि संस्कारः कश्चन भवेत्। तत् सोऽपि संस्कारः वर्णितः सिद्ध्यध्याये 27तमे अध्याये। अतः अत्र केवलं नाट्यशास्त्रे नटानामेव कृते उपदेशः प्रदत्तः अथवा कवीनामेव कृते उपदेशः प्रदत्तः। ये प्रेक्षकाः सन्ति, नाट्यस्य अवलोकनाय ये उपस्थिताः भवन्ति, तेषां कीदृशी मनोवृत्तिः तेषां भवेत् इति अत्र न वर्णितम् इति तु न। तेषामपि संस्काराय अत्र व्यवस्था विहिता। यतो हि ते यदि सुसंस्कृताः न भवन्ति, ते यदि नाट्ययज्ञे प्रतिभागिनो भवितुं ते संस्कारं नैव यदि धारयन्ति, तदानीं तेऽपि अधिकारिणो नैव स्युः। अतएव तेषामपि वर्णनम् अत्र कृतं। तो कस्य वा कृते, केषां कृते नाट्यवेदस्य सृष्टिः जाता इत्यस्य प्रश्नस्य समाधानाय नटानां कृते तु सञ्जातैव, किन्तु सार्ववर्णिकः पञ्चमोऽयं वेदः इति वर्णितं। तो सर्वेषां वर्णानां जनाः अस्य अवलोकनाय अधिकृताः भवन्ति, किन्तु तेषामपि सुसंस्कारः भवेत् इति अत्र वर्णितम्। कति अङ्गानि अस्य नाट्यस्य भवन्ति इति अस्य प्रश्नस्य समाधानं तु सम्पूर्णे नाट्यशास्त्रे विहितं। यतो हि बहूनि अङ्गानि यत्र तत्र प्रत्येकम् अध्याये नाट्यस्य अङ्गानि वर्णितानि सन्ति। साकल्येन 11 अङ्गानि षष्ठे अध्याये वर्णितानि सन्ति। रसाः, भावाः, अभिनया, धर्मी, वृत्ति, प्रवृत्तयः, सिद्धि, स्वरास्तथा तोद्यं, गानं, रङ्गश्च संग्रहः इति 11 अङ्गानि नाट्यस्य षष्ठे अध्याये दशमकारिकायां वर्णितानि सन्ति। किन्तु एतेषामपि अङ्गानां नाना उपाङ्गानि भवन्ति।
एवं सहस्रशः अङ्गानि अस्य नाट्यस्य जायन्ते तेषाम् उपाङ्गानामपि अनुशक्तानि अन्यानि अन्यानि अङ्गानि भवन्ति इति कृत्वा महान् विस्तारः नाट्यस्य भवति। तु कत्यङ्गः इति यः प्रश्नः वर्तते, नाट्यं नाम नाट्यवेदो नाम कत्यङ्गः, कति अङ्गात्मकोऽयं वेदो वर्तते इति यः प्रश्नः, तस्य समाधानं तु प्रथमाध्यायात् अन्तिमम् अध्यायं यावत् अन्तिमात् अध्यायात् तत्र तस्य समाधानं विहितं। यतोहि भरतमुनिना स्वयमेव कथितं यत् संसारे यत् किमपि दृश्यते अस्माभिः अस्मिन् जगति सर्वमपि दृश्यमानं वस्तु नाट्यस्य अङ्गं भवितुम् अर्हति। यतोहि सर्वमेव जगत् अत्र उपस्थाप्यते। तस्मिन् जगति यद्यद् अस्माभिः अनुभूयते, दृश्यते, चर्मचक्षुभिर्वा दृश्यते, मनसि वा अनुभूयते, तस्य सर्वस्य उपस्थापनं नाट्ये भवति। अतएव नास्ति तादृशं किमपि वस्तु यत् नाट्यङ्गायमानं न स्यात् इति कृत्वा नाट्यस्य अनन्त्यमपि भरतमुनिना बहुशः अत्र वर्णितं वर्तते। अतएव कत्यङ्गात्मको नाट्यवेदः वर्तते इत्यस्य समाधानं तु विस्तरशः सर्वस्मिन्नपि नाट्यशास्त्रे विहितमेव। प्रमाणम् अस्य किम् इति यः प्रश्नः उपस्थापितः वर्तते। लोको वेदस्तथाध्यात्मं त्रिविधं प्रमाणं त्रिविधं स्मृतम् इति भरतमुनिना कथितम्। यद्यपि दर्शनशास्त्रे प्रत्यक्षम् अनुमानम् उपमितिः शब्दः इति क्वचित् 4 प्रमाणानि, क्वचित् 6 प्रमाणानि, क्वचित् 3 प्रमाणानि स्वीकृतानि वर्तन्ते। एतत्तु किञ्चित् भिन्नं शास्त्रम्। अत्र लौकिकानि प्रमाणानि अथवा दर्शनेषु यानि यानि प्रमाणानि स्वीकृतानि तानि तु वर्तन्ते, यतोहि तेषां तु प्रत्याख्यानं न कृतं, तेषाम् अस्वीकृतिस्तु न कृता। किन्तु लोको वेदः तथा अध्यात्मं प्रमाणं त्रिविधं स्मृतम् इति अस्य शास्त्रस्य विशिष्टं प्रमाणत्रयं भवति इति भरतमुनिना कथितम्। किं प्रमाणम् इत्यस्य व्याख्यायाम् अभिनवगुप्तेन भिन्ना व्याख्या कृता, सा तु मया नैव उरीक्रियते। किं प्रमाणं, कीदृशः अस्य विस्तारः वर्तते, कियान् अस्य विस्तारः, प्रमाणम् इति तु मानम् इत्यस्मिन् अर्थे तेन व्याख्या कृता। किन्तु भरतमुनिना स्वयमेव प्रमाणत्रयं वर्णितं, तदेव अस्माभिः ग्राह्यम्। तो लोकः, अयं यः लोकः दृश्यते, दृश्यमानं सर्वमपि जगत् नाट्यस्य कृते, नाट्यप्रयोक्तॄणां कृते, नाट्यरचयितॄणां कृते प्रमाणं भवति। यतोहि लोके यद्यद् दृश्यते तस्य उल्लङ्घनं नैव करणीयं। लोकात्मकं भवेत् नाट्यं, लोके नैव अस्य सिद्धिः भवेत्। तो लोके यदि किञ्चित् तत्त्वं नैव सिद्ध्यति तर्हि तस्य अत्र उपस्थापनं नैव क्रियेत, अन्यथा तु तस्य विश्वसनीयता न स्यात्। तो लोकप्रमाणं सर्वप्रथमं ग्राह्यम्। इदं तु प्रथमं प्रमाणं। तो आधारभूतं प्रमाणं तु वर्तते लोकप्रमाणम्। अनन्तरं च वेदोऽपि प्रमाणं। वेदो नाम किं? नाट्यवेदः। यं नाट्यवेदम् अधिकृत्य एतत् शास्त्रं प्रणीतं वर्तते, सोऽपि नाट्यवेदः प्रमाणं तु वर्तते एव। तस्मिन् नाट्यवेदे शास्त्ररूपेण यद्यत् कथितं तत्सर्वं प्रमाणतया भरतमुनिना यद्यत् कथितम् अस्मिन् नाट्यशास्त्रे तदपि एकं प्रमाणं। लोकः प्रथमं प्रमाणं, वेदः द्वितीयं प्रमाणं, अध्यात्मं तृतीयं प्रमाणम्। आत्मनि इति अध्यात्मं। तो आत्मनि, अंतरात्मनि यद्यत् अनुभूयते तस्य प्रमाणं स्वीकृत्य प्रवर्तनीयम्। यदा लोकेन नैव समाधानं भवति, यदा शास्त्रेणापि समाधानं न भवति, तर्हि आत्मनि अवलोकनं करणीयम् इति भरतमुनिः कथयति। यद् अंतरात्मनि नटः कविर्वा पश्येत्, अंतरात्मनि सर्वेषां प्रश्नानां वा समाधानं स्यात् इति अत्र काचन एतादृशी प्रक्रिया वर्णिता वर्तते। तो अन्येषु देशेषु या नाट्यपरंपरा विकसिता तत्र अध्यात्मस्वरूपं तथा नैव समुन्मीलति। यादृशम् अध्यात्मतत्त्वं नाट्यशास्त्रे नाट्यप्रयोगचर्चायां समुन्मीलति। एतत्तु यदा अभिनय विषये चर्चां करिष्यामः तदा विस्तरशः प्रतिपादयिष्यामः। विशिष्य सात्विक अभिनय कथं भवति तत्तु समाधिमास्थाय एव कर्तुं शक्यते। कविरपि समाधिमास्थाय एव काव्यं
रचयितुं शक्नोति। तो तत्तु अध्यात्मतत्त्वं भवति, अन्तरात्मनि अधिष्ठितः सन् रचयति। यथा ब्रह्मा एतत् जगत् रचयति समाधिमास्थाय, तथैव नटो वा कविर्वापि समाधिमास्थाय नाट्यसृष्टिं काव्यसृष्टिं वा विधत्ते। तो तस्य अध्यात्मतत्त्वम् अवश्यमेव ज्ञेयम्। एतत् तृतीयं प्रमाणम् इति प्रमाणत्रयम् अत्र वर्णितं। 25तमे अध्याये विशिष्य वर्णितं। क्वचित् परस्ताद् अवसरः न स्यात् इति कृत्वा मया प्रमाणत्रयस्य चर्चा अत्रैव विहिता। 25तमे अध्याये लोको वेदस्तथाध्यात्मं प्रमाणं त्रिविधं स्मृतं, वेदाध्यात्मपदार्थेषु प्रायो नाट्यं प्रतिष्ठितम्। एतेषु त्रिष्वपि नाट्यं प्रतिष्ठितं वर्तते, वेदे लोके अध्यात्मे च इति। एतत् भरतमुनिः कथयति। लोकसिद्धं भवेत् सिद्धं नाट्यं लोकात्मकं तथा। आधारभूतं प्रमाणं तु लोक एव वर्तते, यथा मया कथितं। तो लोकसिद्धमेव अत्र सर्वं सिद्धं भवति, ग्राह्यं भवति, नाट्यं लोकात्मकं भवति। क्वचित् क्वचित् तु शास्त्रेण सर्वस्य तत्त्वस्य निर्णयः कर्तुं नैव शक्यते। यतोहि शास्त्रं तु एकेन प्रोक्तं, भरतमुनिना वा प्रोक्तं, तत् सर्वं नैव विश्राम्यति। अतएव परस्ताद् आचार्यैः अन्यानि शास्त्राणि प्रणीतानि। अन्येषामपि आचार्याणां नाट्यशास्त्राणि सन्ति। यथा पाणिनेः व्याकरणं वर्तते, अनन्तरं च इन्द्रस्य व्याकरणं वर्तते, चान्द्रव्याकरणं वर्तते, अन्येषामपि व्याकरणग्रन्थाः सन्ति। तथैव भरतमुनेः नाट्यशास्त्रं वर्तते, अन्येषामपि आचार्याणां नाट्यशास्त्रग्रन्थाः सन्ति। तो एकेनैव आचार्येण एकेनैव मुनिना सर्वं नैव एकस्मिन् ग्रन्थे सङ्कलयितुं शक्यते। अन्यैरपि ग्रन्थाः प्रणेतव्याः भवन्ति, यतोहि शास्त्रस्य सीमा भवति। सर्वं ज्ञानं तत्र नैव विश्राम्यति। किन्तु लोकस्तु अनन्तः वर्तते, तो लोके तु सर्वं प्रसृतं वर्तते। अतएव शास्त्रेण यत् किमपि ज्ञातुं न शक्येत तद् लोकात् जानीयात्। तो शास्त्रेण सर्वस्य निर्णयः कर्तुं नैव शक्यते इति 25तमे अध्याये तेन कथितम्। अतएव लोकं प्रति तत्र उपसर्पणं विधेयम्। लोके लोकस्य अवलोकनं करणीयं। लोकव्यवहारः कथं भवति, यथा कविनापि लोकव्यवहारस्य अध्ययनं करणीयम्, अन्यथा तु काव्यनिर्माणे तस्य सम्पूर्णता समग्रता वा न स्यात्। एवं नटेनापि नाट्यकर्तृणापि लोकस्य तत्र परिवेक्षणं परिशीलनं वा करणीयम्। लोकस्वभावं सम्प्रेक्ष्य नराणां च बलाबलं संभोगं च युक्तिं च ततः कार्यं तु नाटकम्। लोकानां जनानाम् अस्मिन् संसारे कीदृशः व्यवहारः, कीदृशः स्वभावः, एतत् सर्वं सम्प्रेक्ष्य सर्वं सम्यक् ज्ञात्वा प्रवर्तनम् अत्र विधेयम्, अत्र प्रवर्तितव्यम्। एवं तत्र भरतमुनिना विस्तरशः लोकस्वरूपम् अत्र वर्णितम् इति कृत्वा तत्र प्रमाणत्रयं वर्णितं। तो नाट्यवेदः कथम् उत्पन्नः, कस्य कृते उत्पन्नः, कति अङ्गानि अस्य सन्ति, किम् अस्य प्रमाणं वर्तते, कानि कानि प्रमाणानि वर्तन्ते अस्य, प्रयोगश्चास्य कीदृशः इति पञ्चमः प्रश्नः। तो अस्य प्रश्नस्य समाधानमपि सर्वस्मिन्नपि नाट्यशास्त्रे आद्यन्तं विहितं। यतोहि प्रयोगः कीदृशः भवति इति भरतमुनिः मया के प्रयोगाः कथं कृताः इति तत्र सूचयति। तो प्रथमे एव अध्याये मया समुद्रमन्थनस्य समवकारस्य त्रिपुरदाहस्य डिमस्य च प्रयोगः कृतः, कथं च कृतः इति तत्र प्रथमे एव अध्याये वर्णयति। तत्र केवलं तिस्रो एव वृत्तयः आसन्। अनन्तरं च भगवता शिवेन शङ्करेण असौ उपदिष्ट यत् कैशिकी वृत्तिरपि अत्र योज्या, तेन चतुर्थी कैशिकी वृत्तिः तत्र संयुक्ता संयोजिता इति सर्वम् ऐतिह्यं सर्वम् इतिहासम् असौ वर्णयति। तो प्रयोगः कीदृशः भवति, अस्मिन् इतिहासनिरूपणेनापि अनेन इतिहासनिरूपणेनापि असौ प्रतिपादयति कीदृशः प्रयोगः भवति इति सिद्धान्तदृष्ट्यापि। अभिनयः कथं भवति, अभिनयस्य के प्रकाराः भवन्ति इति अष्टमादध्यायात् प्रायशः पंचविंशतितमं षड्विंशतितमं वा अध्यायं यावत् अभिनयस्य सर्वेपि विषयाः संगृहीताः सन्ति। परस्तादपि
ये संगीतस्य अध्यायाः सन्ति तेषां निरूपणेऽपि प्रयोगः कथं भवति, यतोहि सङ्गीतस्य संयोजनं कथं स्यात्, ध्रुवा गीतीनां संयोजनं कथं स्यात् इति तत्र वर्णितं। तो तत्रापि नाट्यप्रयोगः एव वर्णितः वर्तते। तो प्रयोगप्रधानं भवति नाट्यशास्त्रं। तो प्रयोगस्य वर्णनं तु सर्वत्र यत्र यत्र नाट्यं निरूप्यते तत्र तत्र स्यादेव। अत एव प्रयोगश्चास्य कीदृशः इति यः पञ्चमः प्रश्नः, तस्य समाधानम् आद्यन्तं नाट्यशास्त्रे सर्वत्र विहितम् इति। नाट्यशास्त्रे प्रश्नपञ्चकसमाधानरूपेण कथं विषयप्रतिपादनस्य अन्वितिः वर्तते इति अस्माभिः ज्ञातुं शक्यते। अनन्तरं च संक्षेपेण नाट्यशास्त्रस्य परिचयार्थं मया अत्र ये 37 अध्यायाः सन्ति, क्वचित् 36 अध्यायाः सन्ति, क्वचित् च 37 अध्यायाः सन्ति, तेषां संक्षेपेण रूपरेखा अत्र प्रदीयते, येन नाट्यशास्त्रे किं किं वस्तु वर्तते इति सामान्य ज्ञानं स्यात्। यथा मया कथितं यत् प्रथमे अध्याये नाट्योत्पत्तिः वर्णिता, किन्तु केवलं नाट्योत्पत्तिरेव अत्र नैव वर्णिता। नाट्यस्य स्वरूपं, नाट्यस्य माहात्म्यं, नाट्यस्य अधिकारी विषय प्रयोजनम् इत्यपि अत्र वर्णितं वर्तते। तो अनुबन्धचतुष्टयस्यापि प्रतिपादनम् अत्र विधाय नाट्यस्य स्वरूपं च वर्णयित्वा नाट्योत्पत्तिं यत् मुनिभिः यथा पृष्टं तथा भरतमुनिः अत्र निरूपयति इति प्रथमाध्यायस्य वस्तु वर्तते। द्वितीये अध्याये प्रश्नः उदयति यद् भरतमुनिः वर्णयति यद् मया एतादृशाः प्रयोगाः पूर्वं विहिताः, अनन्तरं च क्वचित् विघ्नः समजायत, तेन प्रेक्षागृहस्य निर्माणं, नाट्यमण्डपस्य निर्माणं भवतु इति तत्र आवश्यकता अनुभूता। नाट्यमण्डपनिर्माणं विश्वकर्मणा विहितं। तेन अयं प्रश्नः आयाति यत् प्रेक्षागृहस्य नाट्यमण्डपस्य निर्माणं कथं करणीयम् इति। द्वितीये अध्याये अयं विषयः वर्णितः, नाट्यमण्डपनिर्माणं, प्रेक्षागृह निर्माणं। प्रेक्षागृहे निर्मिते सति तत्र देवतानाम् अधिवासनं कार्यं। तत्र प्रत्येकं भागे नाट्यमण्डपस्य काचन देवता अधिवसति। देवतायाः अधिष्ठानं नाट्यमण्डपे प्रत्येकं कोणे भवति इति। यथा यज्ञमण्डपं तत्र यज्ञमण्डपे देवानाम् आवाहनं क्रियते, ते देवाः तत्र अधिष्ठिताः जायन्ते। तथैव अत्र नाट्यमण्डपे निर्मिते सति देवानाम् आवाहनं विधीयते। ते च देवाः अस्य नाट्यमण्डपस्य नानाभागेषु अधिष्ठिताः भवन्ति, तेषां च पूजनं करणीयम्। अत एव अयं प्रश्नः समुदयति यद् रङ्गमञ्चे नाट्यमण्डपे वा अधिष्ठितानां देवानां वा पूजनं कथं करणीयम्। तो अस्य समाधानाय तृतीये अध्याये रङ्गदैवतपूजनम् इति वस्तु इति विषयः वर्णितः। अनन्तरं च नाट्यस्य तत्र प्रारम्भाय कर्णानाम् अङ्गहाराणां च ज्ञानम् अपेक्षेत, पिण्डिबन्धानाम् अपि ज्ञानम् अपेक्षेत। अतएव चतुर्थे अध्याये कर्णानाम् अङ्गहाराणां पिण्डिबन्धानां च निरूपणं, रेचकानामपि निरूपणं चतुर्थे अध्याये विहितं। यतोहि यदा भरतमुनिः आदिष्टः शिवेन यद् अत्र कैशिकी वृत्तिरपि योज्या, तो कैशिकी वृत्ति तु नृत्यात्मिका भवति, तत्र नर्तनं प्रामुख्येन भवति। नर्तने तु कर्णानाम् अङ्गहाराणां संयोजनं भवति। अत एव अयं प्रश्नः तत्र प्रादुर्भवति यत् कथं अङ्गहाराणां कर्णानां च प्रयोगः करणीयः। एतेषाम् उपदेशः चतुर्थे अध्याये विहितः। अनन्तरं च नाट्यस्य प्रदर्शनात् प्राक् पूर्वरङ्गः करणीयः इत्यपि तत्र विषयः आयाति। पञ्चमे अध्याये पूर्वरङ्गस्य प्रतिपादनं विहितं। पञ्चसु अध्यायेषु मुहुर्मुहुः भरतमुनिना रसस्य तत्र चर्चा विहिता, रसस्य नामग्रहणं कृतं। यतोहि नाट्यस्य उत्पत्तिः कथं जाता इति वर्णने एव रसान् अथर्वणादपि, अथर्ववेदात् रसतत्त्वस्य सङ्ग्रहः कृतः इति वर्णितं। देवाः रसं प्रादुः, रसं प्रदत्तवन्तः इत्यपि तत्र वर्णितम्। अंशांशैः भाषितं भावान् रसान् रूपं बलं तथा। अस्मिन् नाट्ये
यद् रूपं रसं रसात्मकता वा बलं यद् वर्तते तत्तु देवानां प्रभावेण वर्तते। देवैः तत् प्रदत्तं भवति। यतोहि अत्र देवात्मकं तत्त्वम् अत्र विलसति, देवा अत्र अधिष्ठिता भवन्ति। तो तेषां दिव्यप्रभावेण रससृष्टिरत्र जायते इत्यपि कथितं। तो रसं बलं भावान् स्वकीयैः अंशैः ते प्रदत्तवन्तः इति यत् कथितं प्रथमे एव अध्याये 63तमायां कारिकायां। तेन अयं प्रश्नः उदेति यत् रसो नाम किम्, रसस्य स्वरूपं तत्र वक्तव्यं स्यात् इति। षष्ठे अध्याये रसस्य विशदं स्वरूपं प्रतिपादितं। रसैः सह भावानां वस्तुतः सम्बन्धः वर्तते, अतएव सप्तमे अध्याये भावानां निरूपणं विस्तरशः विहितम्। अनन्तरं च कीदृशः प्रयोगः भवति, अभिनयेन प्रयोगः अस्य क्रियते। तेन अष्टमादध्यायात् अभिनयस्य चर्चा तत्र उत्थापिता वर्तते। अष्टमे अध्याये आङ्गिकस्य अभिनयस्य निरूपणं प्रारभ्यते। तत्र अङ्गाभिनयः प्रथमं प्रतिपादितः। षट् अङ्गानि भवन्ति। शिरस् भवति, शिरः भवति, ग्रीवा भवति, पार्श्वद्वयं भवति, कटी भवति, हस्तौ च पादौ च इति कृत्वा षट् अङ्गानि यानि भवन्ति तैः कथम् अभिनयः, तेषां कथं प्रयोगः नाट्याभिनये करणीयः इति भेदोपभेदसहितम् अस्मिन् अष्टमे अध्याये प्रतिपाद्य, अनन्तरं च हस्ताभिनयमपि विस्तरशः प्रतिपाद्य नवमे अध्याये उपाङ्गाभिनयं प्रतिपादयति। मुखान्तरवर्तीनि यानि अङ्गानि भवन्ति तानि उपाङ्गानि कथ्यन्ते। नेत्र, भ्रू, अधरः इत्यादीनि, नासिकापि तत्र भवति, चिबुक तत्र भवति इति एतेषाम् उपाङ्गानां कथं प्रयोगः करणीयः नाट्याभिनये इति नवमे अध्याये प्रतिपाद्य, अनन्तरं च अन्ये केचन अभिनयसम्बद्धाः विषयाः दशमे, एकादशे, द्वादशे च अध्याये भरतमुनिना उपात्ताः। दशमे अध्याये चारी विधानम्, एकादशे अध्याये मण्डलरचना, द्वादशे अध्याये गतिप्रचारः, आसन विधानम्, त्रयोदशे अध्याये कक्षा विभागः इति विषयाः चर्चिताः सन्ति। एते सर्वेपि अत्यन्तमेव उपादेयाः विषयाः नाट्यप्रयोक्तॄणां कृते विशिष्य वर्तन्ते। यतोहि चारिभिः प्रसृतं नृत्यम् इति तत्र कथितं। चारिभिर्विना नृत्तं नैव जायते, नृत्तं नैव भवति। एवमेव मण्डलरचनां विनापि नृत्तं नाट्यप्रयोगो वा नैव भवेत्। आधुनिकं ये रङ्गमञ्चं प्रकुर्वते, आधुनिकं नाट्यं ये कुर्वन्ति तेपि चारीणां मण्डलानां च प्रयोगं कुर्वन्ति, किन्तु ते अभिज्ञाय क्वचित् कुर्वन्ति। एतेषाम् एतादृशं सूक्ष्मं ज्ञानं तेषु नैव वर्तते। अत्र तु आकाशिकीचार्य, भूमिचार्य इति 32 चार्यो निरूपिताः, एवं मण्डलानि वर्णितानि सन्ति। तो तेषां कथं मण्डलात्मिका रचना रङ्गमञ्चे भवेत् इति निरूपणं वर्तते। गतयः कथं स्युः, कथं कस्य पात्रस्य कीदृशी गतिर्भवेत् इत्यपि ज्ञेयं वर्तते। आसनविधानमपि अत्रैव वर्णितं। कक्षाविभागः अत्यन्तमेव उपादेयः विषयः वर्तते। यतोहि यत् रङ्गपीठं, रङ्गशीर्षं वा वर्तते तत्तु अत्यन्तमेव लघुक्षेत्रं वर्तते। तत्र कथं सर्वं प्रदर्श्यं भवेत्, तत्र उद्यानं वा, श्मशानं वा, राजप्रासादो वा कथं प्रदर्शनीयः इति कक्षाविभागेन प्रदर्शनीयः स्यात्। तो गतिविशेषेण, मण्डलविशेषेण, परिक्रमाविशेषेण तत्र एकस्याः कक्षायाः अन्यस्यां कक्षायां गमनेन वा नानादृश्यानि कथं प्रदर्श्यन्ते इति सर्वम् अत्र त्रयोदशे अध्याये वर्णितं वर्तते। अनन्तरं च एकादश अङ्गानि यानि वर्णितानि तेषामपि निरूपणम् एतेषु अध्यायेषु क्रमशः एवमेव क्रियते। तो धर्मी वृत्ति प्रवृत्तयः इति रसाभावा अभिनया इति त्रीणि तत्त्वानि सन्ति। अनन्तरं च धर्मी वृत्ति प्रवृत्तयः एतानि त्रीणि तत्त्वानि भवन्ति। एवं षट् तत्त्वानि अत्यन्तमेव आभ्यन्तरतत्त्वानि भवन्ति नाट्यस्य कृते। तो षष्ठे अध्याये रसानां, सप्तमे भावानां, अष्टमाच्च अभिनयानां प्रतिपादनं यत् कृतं तस्मिन्नेव क्रमे अत्र धर्मी इति अत्यन्तमेव महत्त्वपूर्णं तत्त्वं वर्तते। धर्मी तु इति कर्तव्यता,
सर्वमपि ज्ञायते किन्तु नाट्ये तस्य रूपान्तरणं कथं भवेत्, लोकोऽपि दृष्टः, लोकव्यवहारः कथं भवति, अभिनयः कथं भवति इत्यपि ज्ञातं, किन्तु नाट्यव्यवहारे तस्य कथं संक्रांतिः करणीया इति नैव ज्ञायते। तत्तु धर्मी प्रयोगेण ज्ञायते। नाट्यधर्मी लोकधर्मी इति द्विविधा धर्मी अत्र 13 एव अध्याये वर्णिता। स तु अत्यन्तमेव महत्वपूर्णः विषयः, न केवलं नाट्यप्रयोक्तीनां कृते अपि तु ये काव्यशास्त्रस्य सौन्दर्यशास्त्रस्य अध्ययनं कुर्वन्ति तेषामपि कृते अयं विषयः अत्यन्तमेव उपादेयः वर्तते। अस्मिन्नेव अध्याये चतुर्विधाः चतस्रः प्रवृत्तयोऽपि वर्णिताः। तो चत्वारः अभिनयाः भवन्ति, आङ्गिकं, वाचिकं, सात्विकं, आङ्गिकं, वाचिकं, सात्विकं, अन्यदपि अभिनयः भवति। एवं चत्वारो ये अभिनयाः भवन्ति तदनुसृत्य चतस्रः वृत्तयः अत्र भवन्ति। कैशिकी, भारती, सात्वती, आरभटी। आहार्यो नाम चतुर्थः अभिनयः, स मया विस्मृतः। तो आङ्गिकं, वाचिकं, सात्विकम्, आहार्यश्च अभिनयः तेषाम् अनुक्रमेण तेषामेव अनुकूलतया चतस्रः वृत्तयः भवन्ति, तेषामेव अनुकूलतया चतस्रः प्रवृत्तयः भवन्ति। तत् सर्वं सातत्येन परस्परसम्बद्धं वर्तते इत्यपि भरतमुनिना अस्मिन् शास्त्रे प्रदर्शितं। तो नटेन देहस्य तत्र विनियोगः करणीयः, तेन आङ्गिकः अभिनयः भवति। नटेन स्वकीयवाण्याः वाचः वा प्रयोगः करणीयः, तेन वाचिको अभिनयः भवति। नटेन स्वकीयस्य सत्त्वस्य आध्यात्मतत्त्वस्य समाधौ अवस्थाय मनस्तत्त्वस्य वा प्रयोगः करणीयः। सत्त्वं नाम किं? सत्त्वं नाम मनःप्रभवम्। तो सत्त्वे अवस्थाय समाधौ अवस्थाय अभिनयः करणीयः। तादृशः यः अभिनयः भवति स तु सात्विकः अभिनयः भवति। तो बाह्यानि यानि वस्तूनि भवन्ति तानि उपादाय तानि आभ्यन्तरीकृत्य यथा अभिनयः क्रियते तत्तु आहार्याभिनयः भवति। तो चतुर्धा अभिनयः भवति। एवमेव चतुर्विधैः अभिनयैः सम्बद्धाः चतस्रः वृत्तयो भवन्ति। चतस्रिभिः वृत्तिभिः सम्बद्धाः चतस्रः प्रवृत्तयो भवन्ति। एवं परस्पर सम्बद्धत्वं परस्पर अनुस्यूतत्वं नाट्यशास्त्रे प्रदर्शितम्। अनन्तरं च अत्यन्तमेव महत्वपूर्णं तत् प्रतिपादनं 14 अध्याये वर्तते वाचिकाभिनयस्य। तो वाचिकस्य अभिनयस्य सम्यक् ज्ञानं न भवति यदि छन्दसां ज्ञानं न स्यात्। यतोहि छन्दांसि तेन कथनीयानि भवन्ति, पठितव्यानि भवन्ति, क्वचित् गेयानि वा स्युः। छन्दशास्त्रस्य ज्ञानं विना नाट्यशास्त्रस्य ज्ञानं न भवति। अतएव 14, 15 च अध्यायद्वये छन्दशास्त्रस्य अत्यन्तमेव विस्तरेण प्रतिपादनं विहितम्। एतत् प्रतिपादनं एतावत् महत्वपूर्णं वर्तते यत् पिङ्गलशास्त्रं समग्रम् अत्र विश्रान्तं वर्तते। क्वचिच्च अतिरिक्तानि छन्दांसि यत्र प्रतिपादितानि सन्ति। नाट्यशास्त्रे छन्दशास्त्रधिया यत् प्रतिपादनं वर्तते तत्तु समग्रायामपि परम्परायां वस्तुतः प्रवर्तकं स्वीकरणीयं, तस्य प्रवर्तकत्वं स्वीकरणीयम्। अत्र छन्दसां विवेचनं यथा विस्तरेण विहितं, बहूनां भेदानां च विवेचनं यथा विस्तरेण विहितं, तदपि छन्दशास्त्रस्य इतिहासे अनतिसाधारणं महत्वम् आवहति। अनन्तरं च 16 अध्याये काव्यतत्त्वविवेचनं विहितम्। एतत् सर्वं वाचिकाभिनय प्रतिपादनदृष्ट्या विहितं, किन्तु वाचिकाभिनयस्य स्वरूपम् एतावत् विस्तीर्णं वर्तते यद् अत्र सर्वमपि छन्दशास्त्रं विश्रान्तम्, अत्र सर्वमपि काव्यशास्त्रमपि विश्रान्तम्। यतोहि यदि काव्यशास्त्रं न जानाति तर्हि काव्यस्य पाठं कथं करणीयं, काव्यस्य प्रयोगः कथं करणीयः इति न जानीयात्। कविरपि यदि काव्यशास्त्रं नैव जानाति तर्हि काव्यस्य निर्माणे तस्य तथा समुल्लासः न स्यात् इति कृत्वा 16 अध्याये तत्र काव्यस्य के गुणाः, 10 गुणाः वर्णिताः सन्ति, काव्यस्य अलङ्काराः वर्णिताः सन्ति, काव्यस्य दोषाः वर्णिताः सन्ति, 36 लक्षणान्यपि काव्यस्य वर्णितानि सन्ति। तो लक्षणसम्प्रदायः कश्चन काव्यशास्त्रस्य नाट्यशास्त्रे एव इदं प्रथमतया प्राप्यते। परस्ताच्च लक्षणानां निरूपणं नैव विहितं, तथा परवर्तिनि काव्यशास्त्रे लक्षणानां निरूपणं
तथा नैव जायते यथा भरतमुनिना नाट्यशास्त्रे विहितम्। एतत्तु अत्यन्तमेव महत्त्वपूर्णं प्रतिपादनं नाट्यशास्त्रस्य वर्तते। काव्यलक्षणं षट्त्रिंशत् भाग तत् षट्त्रिंशत् कोटिरूपं तत्र षट्त्रिंशत् कोटयः भवन्ति काव्यलक्षणानां। एतासां षट्त्रिंशत् कोटीनां प्रतिपादनं काव्यलक्षणान्तर्गतं यथा भरतमुनिना विहितं। तत्र परस्ताच्च ये अलङ्काराः सन्ति, केचन गुणाः सन्ति, तेऽपि लक्षणतया तत्र प्रतिपादिताः भवन्ति इति कृत्वा काव्यलक्षणं महत्त्वपूर्णम् अत्र विषयः, महत्त्वपूर्णः विषयः अत्र गृहीतो भवति। अनन्तरं च सप्तदशे अध्याये काकुविवेचनं विहितं, व्याकरणशास्त्रस्यापि विवेचनम् अत्र विहितं। चतुर्दशे अध्याये अन्यत् तथैव च सप्तदशे अध्याये यदि व्याकरणं नैव जानाति तदानीमपि कुशलः अभिनेता भवितुं नार्हति। अत एव वर्णमालायाः ज्ञानात् आरभ्य व्याकरणशास्त्रस्य सर्वेपि विषयाः अत्र परिचयाः, नाट्यशास्त्रान्तर्गतं सर्वेपि विषयाः तेन ज्ञातव्याः। यो यो नाट्यप्रयोक्ता भवति, यो यो नाट्याचार्यः भवति इति एतादृशम् अस्य शास्त्रस्य माहात्म्यं वा वर्तते। एतादृशः विस्तारः महान् परिधिर्वा अस्य शास्त्रस्य वर्तते। तत्र व्याकरणशास्त्रस्यापि समासानां सन्धीनां कारकाणां च ज्ञानम् अवश्यमेव भवेत्, अन्यथा तु तस्य भाषाप्रयोगः साधु न स्यात्, नटस्य कवेर्वा इति कृत्वा व्याकरणविषयः अपि अत्र चर्चिताः। अष्टादशे अध्याये दशरूपकविधानं प्रतिपादितं। दशरूपकाणि सन्ति, नाटकं, प्रकरणं, बाणः, व्यायोगः, समवकारः, डिमः, इहा, मृगः, अङ्कः, वीथिः, प्रहसनं च इति एतेषां दशानामपि रूपकाणां विस्तरशः प्रतिपादनं, तेषां लक्षणानि अत्र दशरूपकविधाने नाम्नि अष्टादशे अध्याये प्रतिपादितानि। सन्धिनिरूपणम् ऊनविंशतितमे अध्याये विहितं। यतोहि नाटके सन्धयः भवन्ति, तेनैव क्रमेण पञ्च अवस्थानां, पञ्च सन्धीनां, पञ्च अर्थोपक्षेपकाणां च प्रतिपादनं विहितं। तो यथा पूर्वेषु अध्यायेषु चतुर्विधा अभिनयः, चतुर्विधा वृत्तयः, चतुर्विधा प्रवृत्तयः इति चतुर्विधात्मकं वस्तु प्रतिपादितं, तथैव अत्र पञ्चात्मकं वस्तु गृहीतं। तो पञ्चकोटयः बहूनां विषयाणां, बहूनां नाट्याङ्गानां भवन्ति। तो पञ्च अवस्था भवन्ति, पञ्च सन्धयः भवन्ति, पञ्च अर्थप्रकृतयः भवन्ति इति तत्र ऊनविंशतितमे अध्याये विस्तरशः प्रतिपादितं। विंशतितमे अध्याये वृत्तीनां निरूपणं विहितं, एकविंशतितमे आहार्याभिनयस्य, द्वाविंशतितमे सामान्याभिनयस्य, अनन्तरं च वैशिकस्य, चतुर्विंशतितमे प्रकृतिनिरूपणं, पात्राणि कीदृशानि भवन्ति, प्रकृतयः कीदृश्यः भवन्ति नाट्यस्य, पञ्चविंशतितमे चित्राभिनयस्य, षड्विंशतितमे अध्याये च त्रिविधानां प्रकृतीनां निरूपणं कृतं, सप्तविंशतितमे अध्याये सिद्धिनिरूपणं विहितं। नाट्यसिद्धिः कथं समवाप्यते इति तु विषयः अत्यन्तमेव विस्तरशः अत्र विवेचितः। तस्य पृथक् चर्चा अस्माभिः परस्तात् करिष्यते। अष्टविंशतितमात् अध्यायात् चतुस्त्रिंशत्तमम् अध्यायं यावत् एतेषु सप्तसु अध्यायेषु सङ्गीतस्य सर्वेपि विषयाः साकल्येन निरूपिताः सन्ति। यत् समग्रं सङ्गीतशास्त्रं वर्तते तद् अस्मिन् नाट्यशास्त्रे गृहीतम्। आतोद्यविधानं, शुशिरविधानं, तालाध्याये 31तमे अध्याये तालस्य स्वरूपं, ध्रुवानिरूपणं 32तमे अध्याये सङ्गीतजातीनां निरूपणं, गायकवादकदोषगुणाः इति 33तमे अध्याये अवनद्वाद्यस्वरूपं, तस्य विवेचनं चेति 34तमे अध्याये इति सर्वेपि विषयाः सङ्गीतशास्त्रस्य अत्र गृहीताः सन्ति। तो भरतमुनिः नाट्यशास्त्रे न केवलं नाट्यस्य विवेचनं करोति, अपि तु काव्यशास्त्रस्य, सङ्गीतशास्त्रस्य, नृत्यशास्त्रस्य, वास्तुशास्त्रस्यापि अत्र विवेचनं भवति इति कृत्वा बहूनि शास्त्राणि अत्र समन्वितानि सन्ति। यतोहि न तज्ज्ञानं, न तच्छिल्पं, न सा विद्या, न सा कला, नासौ योगो, न तत्कर्म, नाट्येऽस्मिन् यन्न दृश्यते इति प्रथमे एव अध्याये कथितं। तो सर्वमपि जगत् अत्र विश्राम्यति, सर्वाः कलाः अत्र विश्राम्यन्ति। तो
तादृशं ज्ञानं किमपि नास्ति यत् नाट्ये नैव उपादीयेत। तो सर्वेपि वेदाः सर्वाण्यपि शास्त्राणि अत्र विश्रान्तानि भवन्ति, अत्र समाहितानि भवन्ति इति कृत्वा एतादृशः विस्तारः अस्य नाट्यशास्त्रस्य, एतादृशः महान् महिमा अस्य नाट्यशास्त्रस्य वर्तते इति नाट्यशास्त्रस्य विषयवस्तु दृष्ट्या संक्षिप्य रूपरेखा मया प्रदर्शिता। अन्तिमयोः अध्याययोः 36तमे 37तमे च अध्याये नाट्यस्य अवतरणं कथं जातं भूलोके इति विषयः प्रतिपादितः। यथा नाट्यस्य उद्भवः सृष्टौ आरंभे कथं जातः, सृष्टे आदिकाले कथं जातः, ब्रह्मणा कथं नाट्यवेदः निर्मितः इति प्रथमे अध्याये वर्णितं, तथैव अन्तिमे अध्याये कथं भूलोके नाट्यस्य अवतरणं जातम् इति नाट्यस्य सम्पूर्ण इतिहासोऽपि अत्र वर्णितः। एतादृशं नाट्यशास्त्रस्य स्वरूपं वर्तते एतस्मिन् नाट्यशास्त्रे तद्वर्णितं। तत्र नानाविद्याः, नानाकलाः, नानायोगाः, नानाशास्त्राणि विश्राम्यन्ति। अतएव ये नाट्यप्रयोगं ये कुर्वन्ति, नाट्ये ये प्रवर्तिता भवन्ति, नाट्यं ये अवलोकयन्ति, तेषामपि सर्वेषां शास्त्राणां, कलानां, शिल्पानां, विद्यानां च ज्ञानं जायते इति अस्य माहात्म्यं वर्तते। अत्रैव विरमामः। नाट्यशास्त्रस्य सामान्यः परिचयः मया दत्तः। धन्यवादाः।